धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुत्सवः मामकः पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यं महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमायुना समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्च कीतान् काशीराजश्च वीर्यवान् पुरोजित् कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वे एव महारथाः अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम नायका मम सैन्यस्य संग्रामं ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदत्ते त्यक्तजीवितः नानाशस्त्रप्रहारणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थितः भीष्ममेवाभिरक्ष्यन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनिद्वच्यै शङ्खं दध्नौ प्रतापवान् ततः शङ्खाश्च वै पणवानकगोमुखः सहस्यैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेते यये युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खोपदन्नतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्ख भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वास शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रौपदो द्रौपदेयाश्च सर्वस्य पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दध्नो पृथक् पृथक् सघोषे धातराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलव्यनुनादयन् अथ व्यवस्थितं दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रब्रूते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यमिदं माह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावन्नेतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान्
कैमय्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे युत्समानो न वेक्षेयम् ययेतेऽत्र समागतः धृतराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवं मुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखत सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र पश्यत् स्थितान् पार्थः पितॄनाथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्टेमं स्वजनं कृष्ण युयुत्सु समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्रते हस्त्वा त्वक्चैव परिदह्यते न शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगै जीवितेन वा येषां मध्ये काङ्क्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्या पितरपुत्रा तथैव च पितामहः मातुला ससुरा पौत्रा शाला सम्बन्धिनस्तथा एतन्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हितो किं नु मयि कृते निहत्य धातराष्ट्रन्न कापीति स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिना तस्सन्नाः वयं हन्तु धृतराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्विजनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलकृष्णं अधर्मे विव्यवत्युत अधर्माविभवात् कृष्ण प्रद्योषन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वास्नेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उस्यादन्ते जातिधर्मा कुलधर्माश्च शाश्वतः उच्छन्न कुलधर्माणां मनुष्याणां जनार्दनं नरके नियतं वासो भवतीत्यनुशुश्रुमा
अहो बद्महतः पापं कर्तुं व्यवसिता वयं जद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः घ्रातराष्ट्राण्डणे हन्यो स्तन्निखेमतरं भवेत्। संजय उवाच एवं मुक्तार्जुनः शङ्खे रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः। हरि ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।